शारदा वर्णानस्तोत्रम् अर्ककोटिप्रतापान्वितामम्बिकाम् आदिमध्यावसानेषु सङ्कीर्तिताम् इष्टसिद्धिप्रदामिन्दुपूर्णानां शारदां सर्वदाहं भजे शारदां वर्णमातृस्वरूपां विकारादृतां वामनेत्रां वसिष्ठादिसंवनदितां पूतचित्तां परां भूतिप्रदां शारदां सर्वदाहं भजे शारदां पापसम्मर्दिनीं पुण्यसम्वर्धिनीं दातृप्रकामां विधात्रीं वरां चित्रवर्णां विशालां विदोषापहां शारदां सर्वदाहं भजे शारदां चम्पकाशोक पुन्नगागमन्दारकैः अर्कमल्ली सुमैर्मालतीशाल्मलैः पूजितां पद्मजां पार्थिवप्रेरकां शारदां सर्वदाहं भजे शारदां मौक्तिकैरिन्द्रनीलैः सुगारुत्मतैः युक्तमुख्याङ्गभूषां यशोवर्धिनीं सत्यतत्त्वप्रियां शान्तचित्तां सुरां शारदां सर्वदाहं भजे शारदां स्वर्णनिहाररूप्याग्रवज्रप्रभैः सर्वहारैः कलापैर्गले मण्डितां सिद्धिबुद्धिप्रदा मुद्धियुक्त्यावहां शारदां सर्वदाहं भजे शारदां सिन्धुकावेरिका नर्मदा सज्जलैः सिक्तपादौ सुतप्ते भुवि स्थापितां चर्विता शेषगर्वां शरण्यग्रगां शारदां सर्वदाहं भजे शारदां शूरमुखैः सदा सेवितां सत्तमां देशिकां यन्त्रमुख्यावृतां देविकां सर्वमाङ्गल्ययुक्तेश्वरीं शैलजां शारदां सर्वदाहं भजे शारदां शारदां सर्वदा यो भजेत् भक्तिमान् सुप्रसन्ना सदा शारदा तस्य वै यच्छति स्वं बलं राज्यमिष्टं सुखं मानवृत्तिं मुदा ह्यायुषं पूर्णकम्।